नमो नमः गोविंद दामोदर स्तोत्रतः त्रयपञ्चाशत् श्लोकः प्रस्तुयते। श्लोक ईदृशः गोपाल वंशीधर रूप सिंधो गोपाल वंशीधर रूप सिंधो लोकेश नारायण दीन बंधो लोकेश नारायण दीन बंधो उच्च स्वरैस्तं वद सर्वदेव उच्च स्वरैस्तं वद सर्वदेव गोविंद दामो दर माधवेति गोविंद दामो दर माधवेति गोविंद दामो दर माधवेति गोविंद दामो दर माधवेति। अत्र सर्वे प्रार्थ्यते उच्चस्वरैः भगवतः नाम संकीर्तनं कर्तुं। भगवतः नामानि उच्चैः गातुं अत्र प्रार्थना क्रियते। उच्चस्वरै त्वं वद सर्वदैव, सर्वदा यदा अवसरः प्राप्यते, सर्वदा इति अर्थे यदा अधिकाधिकः अवसरः प्राप्यते तदैव गोविन्द दामोदर माधव इति नाम त्रयस्य उच्चारणं करणीयम्। यः इन्द्रियाणां नियामकः, यः जितेन्द्रियः, यः इन्द्रियजित् आसीत्, यः वंशीं धृत्वा जनानां मनः रञ्जयति स्म, यः वंशीधरः श्रीकृष्णः अस्ति, यः रूपाणां सिन्धुः रूपसिन्धुः अस्ति, यः रूपं सृष्टवान्, यः सम्पूर्णं जगत् सृष्टवान्, सर्वाणि रूपाणि येन सृष्टानि, स एव रूपवान् अस्ति, स एव रूपसिन्धुः अस्ति, अयं रूपसिन्धुः परमात्मा परमेश्वरः अस्ति, लोकेश लोकस्यैषः लोकानाम् एषः अयं गोविन्दः श्रीविष्णुः श्रीकृष्णः अस्ति, लोकानां परिपालकत्वेन सः लोकेशः कथ्यते, नारायणः जनानां पालकत्वात् जनानां सुरक्षकत्वात् सः नारायणः कथ्यते, सदीनबन्धुः दीनानां दरिद्राणाम् आर्तीनां पीडितानां बन्धुत्वेन सः दीनबन्धुः कथ्यते, अयं विष्णुः, अयं गोविन्दः, अयं दामोदरः, अयं माधवः च उच्चैः कीर्तनीयः, उच्चैः तस्य नाम रटनीयं, रटनेन अन्याः दुश्चिन्ताः न समायान्ति, मनः पवित्रं, तनु पवित्रं, सर्वं पवित्रं भवतीति। नमो नमः।